नमः। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिरदेश्य अव्यक्तं पर्युपासते सर्वत्र अवचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। येषोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अन्येनैव योगेन मां उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां। मय्येव मनः धत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव तदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यसक्तोऽसि कर्तुमध्योगमाश्रितः सर्वकर्मफलत्यागं तथा कुर्यात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः सर्वदुःखसुखक्षमी सन्तुष्टः सततं योगे यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः हर्षवर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः। उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न इष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागे भक्तिमान्यः स मे प्रियः। समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः संकल्पवर्जिताः। तुल्यनिन्दासुकर्णो ये सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान्यो नरः। ये तु धन्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाधानमत्परमा भक्ते सदेति मे प्रियः। ये तु धन्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाधानमत्परमा भक्तः सदेति मे प्रियः। श्रद्धाधानमत्परमा भक्तास्तेऽतीव मे प्रियाः। ॐ तत्सर्गे श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। आत्मने नमः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रज्ञोतिर्गीयते एतद्यो वेदितं प्राहुः क्षेत्रज्ञ एतद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृच्च यद्विकारी यतश्च ययो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः प्रथा ब्रह्मसूत्र
परैश्चैवाहेतुर्मद्भिर्निश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छाद्वेषसुखं दुःखं सङ्गातश्चेतना एतच्चेत्रं समासेन सविकारमुदाहृतम् ममानित्वमभिर्भित्वा मनसाक्षादियाजवम् आचार्योपासनं शौचं संयतात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यमनहङ्कारमेव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम् असक्रीरनविस्वङ्गपुत्रधारतिहादुषु नित्यं च समचित्तत्वानिष्टानिष्टोपपत्तिषु मयि चान्ययोगेन भक्तिरव्यविचारिणी विविक्तदेशसेवित्वा मरतिर्जन्म संसदि अध्यात्मज्ञानविज्ञत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तानज्ञानं यदसोऽन्यथा यत्प्रवक्ष्यामि यद्ध्यात्वा प्रथमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नामुच्यते सर्वतः पाणिपादं तत्सर्वतोक्षिशिरोमुखम् सर्वदा श्रुतिमल्लोके सर्वमानव्यतिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्ववृत्तैव निर्गुणं भोक्तभुक् भूतानामचरं क्षरमेव च सूक्ष्मत्वादज्ञानं दूरस्थं चान्तिके च अविभक्तं च भूतेषु विभक्तमिव च स्थिरं भूतभक्ति च तज्ञेयं विष्णुतविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य निश्चितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः प्रकृतिं पुरुषं चैव विद्यमाना उभवन्तिकरां बन्धत्तकेति तद्धीध्याय मद्भावयो अपपद्यते प्रकृतिं स्वपुरुषं चैव विद्यमानानुभावपि विकरासां गुणान् चैव विद्ये प्रकृतिसम्भवान् परिकरणकर्तृत्वे हेतो प्रकृतिरुच्यते पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषा प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदा सत्योऽधिजन्मसो उपदिष्टानुबन्धा च भर्ता भोक्ता महेश्वरः परमात्मेति चायुक्तोऽस्मिन् पुरुषः परः एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि स भूयो विजायते ज्ञानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये द्वैवजमन्ता सत्त्वान्येभ्योपासते चाप्येव मृत्युमश्रुतिपरायणा यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रसंयोगात् तत्प्रत्येकसर्षवा समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यत्तं यः पश्यति स पश्यति समं पश्यन्ति सर्वत्र समवस्थितमीश्वरं न येनस्यात्मानं ततो याति पराङ्गते तदैव च कर्माणि क्रियमाणानि सर्वशः यदा भूतमृतद्भावामेकस्तामनुपश्यति तदेव संस्कारं कर्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मा वयव्ययः यस्तोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वगतं स्वप्न्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथा मानोपलिप्यते यथा प्रकाशयत्येकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रयोरेव अनन्तं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् अनन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रयोरेव अनन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति
सत्सविते श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां शास्त्रे श्रीकृष्णार्जुनसंवादे ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे वरां सिद्धितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि नोपजायन्ते प्रलयेनोऽप्यभन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनि अहं वेदव्रतः पिता त्वं रजस्तममिति गुणाः प्रकृतिरसम्भवाः विवधन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशमनामयम् सुखसङ्गेन वदनाति ज्ञानसङ्गेन चान्यथा रजोरागात्मकं वृद्धि तृष्णासङ्गसमुद्भवम् तन्निवदनाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्प्रज्ञानजं वृद्धि मोहनं सर्वदेहिनाम् प्रमादानस्य निद्राभिस्तन्निवदनाति भारत सत्त्वं सुखे सञ्जयति यदा कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युपा रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजस्तत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञाने यदा तदा विद्याद्विविद्धं सत्त्वमित्युता लोभप्रवृत्तिरारम्भः कर्मणामशवस्पृहा मनस्येतानि जायन्ते विविद्धे भरतर्षभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च मनस्येतानि जायन्ते विविद्धे गुरुरञ्जना यदा सत्त्वे प्रवृद्धे तु प्रलयत्यादि देहवत् ततोत्तमविदान् लोकान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभमेव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छत् सत्त्वस्वा मध्ये तिष्ठन्ति राजसाः नखञ्जगुणवृत्तिस्थाः गच्छन्ति रामसाः नान्यं गुणेभ्यः निवृत्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वैद्ये मद्भावो सोऽभिगच्छति गुणानेतानतीत्या क्रीडे देहसमुद्भवात् जन्ममृत्युजरा दुःखैर्विमुक्तो न समश्नुते अर्जुन उवाच कैर्विद्यैः स्त्रीन् गुणानेतानतीतो भवति प्रभो हिमाचारः कथं चैत्रां श्रीगुणान् निवर्तते श्रीभगवानुवाच प्रकाशञ्च वृत्तिं च मोहमेव च पाण्डव द्वेषिणं प्रवृत्तानि निवृत्तानि काङ्क्षते उदासीनो वदासीनां प्रयुज्यो न विचार्यते गुणावर्तन्त इत्येवायोऽवतिष्ठति निर्गते समदुःखसुखस्वस्थः समलोष्टास्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मार्गयोग्यविचारेण भक्तियोगेन सेवते गुणानसमतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः मनुतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाः मनुतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाः मनुतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः।
श्रीकृष्णार्पणमस्तु